సమాచారం కోసం 95 న్యూస్ ఇప్పుడు యాప్ లో మీ ముందుకు వచ్చింది. వెంటనే డౌన్లోడ్ చేసుకుని న్యూస్ అప్డేట్ తెలుసుకోండి. ప్రతి క్షణం ప్రజాక్షేమం కోసం. నమస్తే. సంభాషణ సంస్కృత వర్ధనాయ అహం అద్య ఏకాం కథాం శ్రావయితుం ఇచ్చామి. కథాయాః నామ అస్తి సింహస్య గర్జనం. పూర్వం ఏకం అరణ్యం ఆసీత్. తస్మిన్ అరణ్యే ఏకः సింహः నివసతి స్మ. అరణ్యస్య పార్శ్వే ఏవ ఏకः గ్రామः ఆసీత్. గ్రామజనాः సదా సర్వదా సింహస్య గర్జనం శ్రుత్వా తే భీతభీతాः అభవన్. తత్ర అరణ్యం ప్రతి గంతుం అరణ్య మార్గం ప్రతి గంతుం అపి తే భయం అనుభవంతి స్మ. ఏవం బహూని దినాని గతాని అభవన్. ఏకవారం హఠాత్ సింహస్య గర్జనం స్థగనం జాతం. తదా గ్రామజనాः सर्वेपि श्रुतवन्तः यत् प्रायः सिंहः मृतवान्, अतः एव सिंहः गर्जनं न करोति इति. मित्राणि, किमर्थमहम् एतां कथां वदामि इत्युक्ते इदानीं संस्कृतसम्भाषणस्य परिस्थितिः अपि एतादृशरूपेण अस्ति. संस्कृतेन वयं सम्भाषणं न कुर्वन्तः स्मः इति कारणेन संस्कृतभाषा सिंहः मृतः इति जनाः चिन्तयन्ति. यदि संस्कृतज्ञाः सर्वेपि नित्यं निरन्तरं सदा सर्वत्र भ्रमणे, पठने, लेखने, कूर्दने, सम्भाषणे, भोजनसमये सर्वदा अपि संस्कृतेन यदि सम्भाषणं कुर्वन्ति तर्हि संस्कृतेन यदि वयं सर्वेपि सम्भाषमाणाः गर्जामः तर्हि संस्कृतभाषा सिंहः इदानीमपि जीवितः अस्ति इति जनाः चिन्तयन्ति. संस्कृतभाषा पंडिताः, प्रजाः, भारतीयाः सर्वविधाः जनाः अपि नित्यं निरन्तरं च यदि संस्कृतेन सम्भाषणं कुर्वन्ति तर्हि संस्कृतभाषा सिंहः गर्जनं करोति. सः सिंहः न मृतः, सः सिंहः इदानीमपि जीवितः अस्ति इति जनाः चिन्तयन्ति. మిత్రులారా, ఈరోజు సంస్కృత భాషలో మనం సంభాషించడం నేర్చుకోవాలి. यदि वयं संस्कृतेन सम्भाषणं कुर्मः, बालाः, तरुणाः, एवमेव प्रौढजनाः सर्वदाः जनाः अपि संस्कृतेन सम्भाषणं कर्तुं ते आरम्भं कुर्वन्ति. संस्कृतसम्भाषणमेव अस्माकं वेदाङ्गानि एवम् उपनिषत् ग्रन्थान्, साहित्यम्, एवं काव्यानि सर्वविधानि अपि रक्षति इति वयं सर्वदा अपि चिन्तयेम. संस्कृतेन सम्भाषणम् इत्युक्ते साक्षात् सरस्वत्याः, सुरसरस्वत्याः, पार्वत्याः, लक्ष्म्याः च पूजा सदृशमस्ति इति वयं सर्वदा अपि मन्यामहे. अहं सविनयेन निवेदयामि यत् संस्कृतसम्भाषणमाध्यमेन पुनः एकं नावीन्यं लोकं स्रष्टुं वयं मिलित्वा सम्भूय प्रेम्णा, आत्मीयेन, अनुरागेण संस्कृतसम्भाषण आन्दोलने वयं सहभागिनः भवेम. सिंहः, संस्कृतसम्भाषण सिंहः गर्जनं करोति चेतेव सः संस्कृतसम्भाषणसिंहः न मृतः इति जनाः चिन्तयन्ति इति वयं सर्वदा अपि चिन्तयेम. अतः नित्यं संस्कृतेन सर्वत्रापि सम्भाषणं कुर्मः. दोषः भवतु, अदोषः भवतु, किन्तु वयं संस्कृतेन सम्भाषणं कुर्मः. संस्कृतेन सम्भाषणम् इत्युक्ते इदमेकं पुण्यं कार्यम् अस्ति इति वयं सर्वदा अपि चिन्तयेम. इति उक्त्वा अहं वाणीतः विरामं स्वीकरोमि. धन्यवादः.